हरी ओम कारण पर चेत्रूपा कांची पुरसेम्नि काम पीटगता काचन विहरति करुणा कात्मेर स्तबक कोमलांगलता कंचन कांची तिलकं करद्रुत को दन्यवान स्रुनिपासं

कुरते विहृति कांचाँकूलपतसार्वभम सर्वस्व पंचसरशास्त्रभूति पदमाचार्य दृष्टिपातेन कांची सीमुरी काचन मोहयती कामजेता पर्वतियान कुचभरया परतं त्रावयमनया पङ्कजस ब्रह्मचारिलोचनया ऐश्वर्यमिन्दुमौलेनैकाप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरमैदं पर्यं च कास्तिनिगमानां श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानम् കലയ പാടലിമാനം ഭൂമാനം ആധൃത കാഞ്ചി കാഞ്ചീനിലയാ മാധ്യമാരുടയവനടോപം ആഗമവതം സകലി കാമാനന്ദദ്വൈതന്ദലിം വന്ദേ കുചബര തുംഗാവിമകുചരശൃംഗയാമി കാഞ്ചിഗതം गङ्गाधरपरतयन्त्रं शृङ्गाराद्वैततं त्रसिद्धान्तं काञ्चीरत्नविभूषां कामपि कन्दर्पसूतिकापाङ्गीं परमां कलामुपासे परशिव वामाङ्कपीटिकासीनां कम्पातीरचरणं करुणाकोरकितदृष्टिपातानां केलीवनं मनो मे केषाञ्चित् भवतु चिद्विलासानाम् आम्रतुरुमूलवसते आतिमपुरुषस्य नयनपीयूषम् आरब्धयवनोत्सवमाम्नाय रहसमन्तरवलम्बे अधिकाञ्चि परमयोगिभिरातिमपरपीठसीम्निदृशेन अनुपत्यं मम मानसमरुणिमसर्वसम्प्रदायेन अङ्कितशङ्करतेहाङ्कुरितो रोजकङ्कणाश्लेषैः हरिकाञ्चीनित्यतरुणी मद्राक्षं काञ्चिदद्भुताम्बालां मधुरतनुषा महीतरजनुषा नन्दामि सुरभिबाणाजुषा चित्वा पुष्पा कांचीपुरी केलि जो शांभम तु जीव कांतिमुषा मधुरस्मि सिते नरमते मांसल कुच भारम दगमानेन मध्ये कांची मनोमि मनसिज साम्राज्य गर्व बीरेना धरणीमयिम तरणीमयिम पवनमयिम गगन अम्बुमयीमिन्दुमयी अम्बामनुकम्पमादिमामीक्षे लस्थितिमुनिहृदये ज्यानसिमितं तव सदुपकम्पं पेनस्तनभरमीडे मेन ध्वजतन्त्रपरमतात्पर्यम् श्वेतमन्दरहसिते शातामयतेजवाग्मनोतीता సీతాలోచన పాతే పురవైరి సీతనపాతేచసీంని శాస్వతీ మాతానుకరవైపురవైరివిమర్దపులకిత పునతి కాంచీతే సంష్పాయుధవీరసరసపరిపాటీ పుణ్యా కందర్ప ధ్రీపుంకందర్పంపదా వుషా పులినచరీకంపాయ పురమనం పులకనిచులి కురుతే తనిమాైతవలం తరుణారుణ సంప్రదాయ సంప్రదాయనులేఖం తటసీమనికంపాయా సరుణిమసర్వమాద్రమద్రాక్షం పౌష్టికర్మవిపాకం పౌష్పసరం సవిదసీమినికంపాయ आद्राक्षमात्तयोवनमभ्युदयं किञ्चिदशसि मौलेः संसृतकाञ्चीदेशे सरसि जदौर्भाग्यजाग्रदूत्तं से संविन्मये नीलीये सारस्वतपुरुषकारसाम्राज्ये मोदितमधुकरविसिखं स्वातिमसमुदायसारकोदण्डम् ആദൃതാഞ്ചീക്കേലമാതിമമാരുേദമാകലയേ വരരീകൃത കാഞ്ചീപുരീമുപനിരതരവിന്ദകുഹരമധുധാരാ ഉത്തനകളീമുട്ടവലഹരി പാസ്മേ ശംഭോ യന് ശിശുദീർഘലോചനമേന പരിപംദി സന്തതം एकाम्राध जीवितमेवं पददूरमेकमवलंबे मयमान मुकं कांजी मयमान कमपि देवता भेदं दयमान वीच मुहुर्वयमनंदामृतां बुधौ मग्नाः कुतकजुषि कांजी देशे खरिते കുരുത്തെ ജനോ മനോയം കൂലിരിപരിഭൃഢക്കുലൈകമണിദീപേ വീട്ടേ മഹി കാഞ്ചിപുരീ വിപുലസ്തകലസരിമപരവസി വിത്രുമസരത്തെഹം വിഭ്രമസമവായ സം കുവിന്ദഗോത്രാത്രം കോളചരം കമപി നൌമി കംപായ कोलंकटकुच कंभ कुसुमुधवीसारंभम कुटमलितकुच किशोर कुर्वाण कांजिदेश सौहार्द सो कुंकुम सोणनिचित कुशल पदम शंभु सुकृत अन्तःपुरेण शम्भोरमलं क्रिया कापि कल्म्यते काञ्चम् उररीकरोमि सन्ततमुक्मलपालेन लालितं पुंसम् उपकम्पमुचितकेलनमुर्वीधरवं सम्पदुन्मेषम् अंकुरीतनकोरकमकालूतपते आलोके महि कोमलम मा संपसदयाध्यं पुजितकुणित सेजित मणिकांजि कि कांजिपुरे मंजरीतमृदुलहास पिंजरतनुचि पिना की मूलथिन लोलहृद ോചനയുഗലേന ലേഹ്യമാലിതപരമശിവാം ലാവണ്യമൃതരംഗമാലയാം പുഞ്ജിതകരുണമുദിത സിഞ്ജിതമണി കാഞ്ചിക്ക് കാഞ്ചിപുരേ മഞ്ജരിതമൃദുലാസം മംഗളകൈർമ്മമാസു സാരൂപ്യം वदनादविन्दवक्षो वामाङ्कतटीवसम्वती भूत पुरुषत्रितये त्रेधा त्वमेव कामाक्षी वाताङ्करीं भवद्े राधार्यदम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं भोतामृतबीजिमेव विमृजामः कलयाम्यं तस ससधरकलयाङ्कितमौलिममलचिद्वलयाम् अलयामागमपीठीनिलयं वलयां कसुन्दरीमम्बां का सर्वातिपरमसाधकगूर्वानीताय का कामपीठजुषे सर्वाकृतये सोणिमगर्वाय समगृते हृदयम् समया सान्ध्यमयूखैः समया भूत्या सदैव शीलितया उमया काञ्चीरतया समया लभ्येत किं नु तादात्म्यं गन्तोस्तमपदपूजनसन्तोषतरङ्गितश्च कामाक्षी बन्धो यदि भवति पुनः सिन्दोरम्भुभं भ्रमीति शिला कुंडलिकुमारी कुटिले चंडी चरा चर सवित्री चामुंडे गुणिनि गुहारणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी अभिदा कृति भिदा कृति रजिदा कृति रपि चिदा कृति मातः अनहंता त्वमहंवंता भ्रमयसि कामाक्षी सास्विती वैश्वम् शिव शिव पश्यन्ति समं श्रीकामाटि कटाक्षितः पुरुषाः विपिनं भवनममित्रं मित्रं लोष्टं च यवति बिम्बोष्टम् कामपरिपन्धिकामिनिकामेश्वरि कामपीठमध्यगते कामधुघव भवकमले कामकले कामकोटिकामाक्षि मध्ये हृदयं मध्ये निटलं मध्ये सुरूपी वास्तव्यं चण्डकरचक्रकामकचन्द्रसमाभां का नमामि कामाक्षी